योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्माकं सर्वेषां समाराधकाः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः सद्ग्रन्थपरायणाः नैष्ठिकाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य परमया दयया विभोर्वात्सल्येन च अद्य पुनरेकवारं परमपावनेऽस्मिन् दिवसे भाद्रपदमासे शुक्लपक्षे चतुर्दश्यां गुरुवासरे एतदनुसारं सेप्टेम्बर् मासस्य 28तमे दिनाङ्के 23-उत्तर-2000तमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवद्विराजमानं परमात्मानं नत्वा भवतां समेषाम् एकतन्त्रेण स्वागतं च कृत्वा पुनरेकवारं वयं मिलित्वा मङ्गलाचरणं च कृत्वा स्वजीवनं धन्यं कर्तुं सद्ग्रन्थं सेवयामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। तर्हि अस्माभिः तद्ज्ञातं यद् भगवत्पादाः ज्ञापयन्ति, एवं च तदेव ज्ञातुं शक्यते यद् आचार्याः गुरवः यद् ज्ञापयितुम् इच्छन्ति। अन्यथा अस्माकं तत्र प्रवेशः न भवति। यमेवैष वृणुते स तेन लभ्यः। तद्वत् यदि कृपां कृत्वा सद्गुरवः आचार्यचरणाः गुरवः किमपि ज्ञापयन्ति बोधयन्ति चेदेव ज्ञानं भवति। भवतु ज्ञानम् अस्मासु अनादिकालात् अस्मासु ज्ञानं निहितमस्ति, तथापि तस्य ज्ञानस्य परिचयः तेनैव भवति। तेनैव नाम गुरुणा कृपया च। रूपं भगवता दत्तं स्वरूपं गुरुणा कृतं स्वरूपं दर्शितं येन तस्मै श्रीगुरवे नमः। परमात्मना भगवता तु रूपं प्रदत्तम्। अस्माकं शरीरस्य यद् रूपम् अस्ति तत् परमात्मना प्रदत्तं, किन्तु स्वरूपं गुरुणा कृतम्। अतः तादृशाय स्वस्वरूपानुसन्धानं कर्त्रे गुरवे नमः। एवमेव न भवति। अत्र अस्माभिः ज्ञातं भगवत्पादाः ज्ञापयन्ति बोधयन्ति प्रेरयन्ति च। किं सत्यं ज्ञानम् अनन्तं ब्रह्म विशुद्धं परं स्वतः सिद्धं नित्यानन्दैकरसं प्रत्यक् अभिन्नं निरन्तरं जयति। एतादृशस्य ब्रह्मणः
जयः। अतः अत्र उक्तम् एतानि सर्वाण्यपि विशेषणानि सन्ति ब्रह्मणः। किं ब्रह्म अस्ति एतस्य प्रश्नस्य उत्तरं भगवद्गीतायाम् 8मे अध्यायेऽपि वर्तते, किन्तु तत्र पूर्वापरसन्दर्भः भिन्नः अस्ति, अत्र भिन्नः अस्ति। किन्तु ब्रह्मतत्त्वम् इदमेकं तत्त्वं तादृशम् अस्ति यत् तत्त्वम् अस्माभिः मरणात् पूर्वं ज्ञेयमस्ति। तस्मिन् विषये अत्र विविधानि विशेषणानि अस्माभिः ज्ञातानि। सत्यं यस्य सत्ता अस्ति त्रिषु कालेषु तत् सत्यम्। सत्यस्य प्रभावः त्रिषु कालेषु भवति इति कृत्वा तत् सत्यं सत्यमस्ति। भगवन्तः वेदव्यासाः कथयन्ति भागवत महापुराणे वारद्वयं सत्यं परं धीमहि। तादृशस्य सत्यस्य वयम् उपासनां कुर्मः। अतः सत्यस्य महिमानं प्रतिपादयन्तः वेदव्यासाः श्रीमद्भागवत महापुराणे प्रारम्भे प्रथमे श्लोके एव एतस्य महिमानं वर्णयन्ति, प्रतिपादयन्ति। तर्हि इदं सत्यमस्ति, एतस्य सत्यस्य सत्ता, एतस्य सत्यस्य अस्तित्वम्, एतत् सत्यं त्रिषु कालेषु अबाधिततया तिष्ठति, तथैव तिष्ठति। ज्ञानमस्माभिः ज्ञातं यत् स्फुरणात्मकं ज्ञानमस्ति। ज्ञानस्य अर्थः भवति आत्मज्ञानम्। एवं च आत्मज्ञानं स्फुरति। बाह्यजगतः प्रभावेण कदापि ज्ञानोत्पत्तिर्न भवति। अन्तःस्फुरणा भवति चेदेव तत् जागृतं भवति, प्रकटितं भवति। अस्तु, कश्चित् एकः भावः, कश्चित् एकः समर्थः महापुरुषः इच्छति, स्पृशति, वदति, प्रेरयति चेत् भवितुम् अर्हति, किन्तु तद् लघु कारणमस्ति। पश्चात् तु तद् ज्ञानं स्वतः एव स्फुरणं भवति, प्रस्फुटितं भवति, जागृतं भवति। आभ्यन्तरजगति ज्ञानं सुप्तमस्ति चेत् ततः एव जागृतं भवति। किन्तु यथा कश्चित् गुरुः जागरयति तदानीं जागृताः भवामः, नान्यथा स्वतः कालः भवति जागरणस्य, तदानीं वयं जागृताः भवामः। तद्वत् ज्ञानं स्वतः जागृतं भवति वा कश्चित् समर्थः महापुरुषः, कश्चित् गुरुः वा प्रेरयति, जागरयति चेदिदं जागृतं भवति ज्ञानम्। अनन्तं नाम अन्तरहितं ब्रह्मतत्त्वम् अस्ति यस्य अन्तं नास्ति। अतः एतस्य अन्तरहितस्य नित्यं कारणमस्ति, सत्यस्य कारणमस्ति, अनादिरहितमस्ति, अनादिकालादस्ति, पूर्णमस्ति, अनन्तमस्ति। एतानि विशेषणानि अस्माभिः ज्ञातानि। सत्यमस्ति, ज्ञानमस्ति, अनन्तमस्ति, ब्रह्म एतादृशं तत्त्वम् अस्ति। विशुद्धमस्ति। विशुद्धं नाम विशेषतया पूर्णरीत्या इदं शुद्धमस्ति। अत्र मालिन्यं नास्ति। सत्व रज तम इति त्रिभ्यः गुणेभ्यः अपि भिन्नम् इदं तत्त्वं नाम गुणातीतं तत्त्वं वर्तते। अतः अत्यन्तं शुद्धं विमलं विशुद्धं ज्ञानं वर्तते। इदं ब्रह्मतत्त्वं वर्तते। मलरहितम् इदं ब्रह्मतत्त्वम् अस्ति। अतः एतस्य ब्रह्मणः उपासना अनुसन्धानं च अस्माभिः कर्तव्यं वर्तते। कारणम् इदं ब्रह्मतत्त्वं वासनारहितमस्ति इति कृत्वा विशुद्धमस्ति। परम् अस्ति, सर्वातीतमस्ति, शरीरात् भिन्नं, मनसः भिन्नं, बुद्ध्याः भिन्नं, एवं प्रकारेण स्वाभाविकरूपेण इदं तत्त्वमपि द्रष्टारूपेण सदा सर्वदा विद्यमानं भवति। एकमेव वर्तते, अद्वितीयमस्ति। एतदपि विशेषणं वर्तते, नित्यानन्दरूपेण वर्तते। नित्यानन्दैकरसम् इति उक्तमस्ति। नित्यानन्दरूपेण अस्ति। एतत् तत्त्वम्, इदं ब्रह्मतत्त्वं नित्यावस्थायाम् अर्थात् सदा सर्वदा सर्वेषु कालेषु आनन्ददशायाम्, आनन्द अवस्थायाम् एव भवति। आनन्दस्य सारः नाम ब्रह्मतत्त्वम्। यदा मनुष्यः एतस्य रसस्य रसास्वादं करोति तदानीं सः सातत्यपूर्णतया
आनन्दम् अनुभवति। ब्रह्मतत्त्वस्य अनुभवः भवति तस्य अर्थः कः? सः सातत्यरूपेण अनवरततया अखण्डिततया आनन्ददशायां भवति। आभ्यन्तरजगतः प्रसन्नता काचित् भिन्ना वर्तते। बाह्यजगतः प्रसन्नतायाः कारणं बाह्यजगति विद्यमानानि वस्तूनि सन्ति, किन्तु आभ्यन्तरजगतः प्रसन्नतायाः कारणम् आभ्यन्तरजगति विद्यमानम् इदं ब्रह्मतत्त्वम् अस्ति, यत् जागृतं भवति पश्चात् सः नित्यानन्दे भवति। एवं प्रकारेण अस्माभिः तानि तानि विशेषणानि ज्ञातानि, यानि विशेषणानि सन्ति ब्रह्मणः। एवं च एतेषां विशेषणानाम् अनुभवः ऋषिभिः कृतः, पश्चादत्र दर्शितं, किमपि नूतनं न कथितं, किन्तु यावद् वयं न जानीमः तावद् एतत् पुरातनमस्ति, जानीमः चेत् तथा लगति यद् इदं तु नूतनं वर्तते। नूतनं न, अस्माकं जन्मजन्मान्तरस्य इदं कार्यमस्ति, अयम् अभ्यासः अस्ति। अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। एतस्य वस्तुनः यदि मनुष्यः अभ्यासं करोति, तदर्थं यत्नं करोति, तदर्थं प्रयत्नं करोति, पुरुषार्थं करोति, तस्यां दिशि चलति चेत् भवितुम् अर्हति, नान्यथा न। इतः परम् अग्रे भगवत्पादाः एकं नूतनं विषयम् उपस्थापयन्ति। स च विषयः वर्तते ब्रह्मणः जगतः ऐक्यम्। यद् ब्रह्मतत्त्वमस्ति तदेव जगत् अस्ति, किन्तु यदि पृथक् दृष्ट्या अवलोक्यते चेत् भिन्नमस्ति, नान्यथा एकमेव वर्तते, भिन्नं नास्ति इदं तत्त्वम्। ब्रह्मणा यत् सृष्टं, जगदीशेन यत् सृष्टं तत् जगत्। जगत् नाम किं? जगदीशस्य कार्यम् इति जगत्। तर्हि एतस्मिन् विषये इदानीं चर्चा वर्तते। सदिदं परमाद्वैतं स्वस्मादन्यस्य वस्तुनो भावात् न ह्यन्यदस्ति किञ्चित् सम्यक् परमार्थतत्त्वबोधदशायाम्। पुनः अत्र आर्यावृत्तमस्ति एकम्। सत् इदं परमम् अद्वैतं स्वस्मात् अन्यस्य वस्तुनः अभावात् न हि अन्यत् अस्ति किञ्चित् सम्यक् परमार्थ तत्त्वबोधदशायाम् इति पदच्छेदः। इदानीं भगवत्पादाः बहु सरलतया अमुं विषयं स्पष्टयन्ति। इदं परमम् अद्वैततत्त्वम् एव, इदं परमम् अद्वैततत्त्वम् एव सत्यमस्ति, अन्यत् सर्वं मिथ्या अस्ति। कारणम् अद्वैततत्त्वे कदापि कालस्य प्रभावः नास्ति इति कृत्वा तत् परमं सत्यम् अस्ति। ब्रह्मणि प्रभावः न पतति, कालस्य देशस्य, देशकालयोः प्रभावः यत्र नास्ति तद् ब्रह्म, तत् तत्त्वम् इति उक्तमस्ति। देशकालयोः प्रभावः नास्ति। अस्मासु प्रभावः वर्तते देशस्य, अस्मासु प्रभावः अस्ति कालस्य, किन्तु यदि एतयोः द्वयोः प्रभावः नास्ति चेत् तत् तत्त्वमस्ति ब्रह्मतत्त्वम्, तत् तत्त्वमस्ति सत्यतत्त्वम्। आत्मानं विहाय अन्यस्य साक्षात्काराय अस्माभिः प्रवृत्तिः न कर्तव्या वर्तते। प्रवृत्तिः क्व नु कर्तव्या, जीवितव्यं कथं नु वा, एतादृश एकः श्लोकः अस्ति। तर्हि कुत्र प्रवृत्तिः कर्तव्या, कया रीत्या जीवनं यापनीयम् इति प्रश्नः अस्ति। तर्हि अत्र भगवत्पादाः कथयन्ति यत्र परिवर्तनं नास्ति, यद् एकं तत्त्वमेव ज्ञेयमस्ति, यस्य तत्त्वस्य प्रभावः अखण्डिततया अस्ति, यस्मिन् तत्त्वे देशस्य कालस्य प्रभावः नास्ति, तस्य तत्त्वस्य अनुभूतिः कर्तव्या। एवं च आत्मा एकं तादृशं तत्त्वमस्ति यत्र प्रभावः नास्ति देशस्य कालस्य, अखण्डिततया एकस्यामेव दशायां तिष्ठति। आत्मनः अवस्था समाना वर्तते सर्वेषु जन्मसु समाना अवस्था आत्मनः अस्ति इति कृत्वा तद् ज्ञातुं प्रवृत्तिः कर्तव्या।
अन्यत्र प्रवृत्तिः मास्तु। सत्यस्य साक्षात्कारः अर्थात् ब्रह्मणः साक्षात्कारः। ब्रह्मणः साक्षात्कारः नाम आत्मनः साक्षात्कारः। आत्मनः साक्षात्कारः नाम स्वस्वरूपानुसन्धानम्। स्वस्वरूपानुसन्धानम् स्वस्वरूपानुसन्धानम् नाम कोऽहम् इत्यस्य प्रश्नस्य उत्तरम् इति स्वस्वरूपानुसन्धानम् इति ब्रह्मतत्त्वम् इति आत्मतत्त्वम् इति सत्यतत्त्वम् इति यथार्थज्ञानम् इति मूलं ज्ञानम् इति जन्मजन्मान्तरित वासनायाः शुभफलम् एकमेव शुभफलम् अस्ति। किं? मम परिचयः मया सह मम परिचयः। अहं स्वात्मानं जानामि चेत् अयम् उत्तमः परिचयः। सर्वे जानन्ति किन्तु वास्तविकं स्वरूपं न जानन्ति। स्वस्य वास्तविकं स्वरूपं न जानन्ति चेत् अन्यस्य वास्तविकं स्वरूपं कया रीत्या ज्ञातुं प्रभवन्ति? न प्रभवन्ति। तथा च अस्माभिः यदि परिचयः प्राप्तव्यः अस्ति चेत् अन्यस्य परिचयः व्यावहारिकदृष्ट्या भवतु, अल्पः परिचयः अस्ति वा अधिकः परिचयः अस्ति, किन्तु आध्यात्मिकदृष्ट्या यदि परिचयः प्राप्तव्यः अस्ति चेत् शास्त्राणि कथयन्ति स्वस्वरूपानुसन्धानं कर्तव्यं, स्वस्य परिचयः प्राप्तव्यः। कोऽहम् इत्यस्य प्रश्नस्य उत्तरं ज्ञातुम् अस्माभिः यत्नः कर्तव्यः इति अत्र उक्तं वर्तते। एवं प्रकारेण एतत् शुद्धं ज्ञानम्, अद्वैतज्ञानम्। अत्र पुनरेकवारम् अद्वैतशब्दः द्वैतशब्दः अस्माभिः ज्ञेयः अस्ति। अद्वैत ज्ञानं नाम अभिन्न ज्ञानं, भेदरहितं ज्ञानं, पार्थक्यरहितं ज्ञानं। द्वैत नाम तर्हि भेदपूर्णं ज्ञानम् इति। द्वैतशब्दस्य अर्थः अस्ति अन्यथा ज्ञानम्। अन्यथा ज्ञानं नाम जगतः अनुसन्धानम्। अद्वैतं नाम जगदीशस्य ज्ञानम्, द्वैतं नाम जगतः ज्ञानम्, अन्यथा ज्ञानम्। यद् ज्ञेयमस्ति तस्मात् भिन्नं ज्ञानम्। यद् ज्ञातुं योग्यं ज्ञेयमस्ति तद् ज्ञातुं प्रयासः न क्रियते, अन्यत्र प्रयासः क्रियते, अन्यथा ज्ञानमस्ति चेत् तद् द्वैतज्ञानमस्ति। एवं च अत्र एतस्मिन् मार्गे भगवत्पादाः कथयन्ति मम वादस्तु अद्वैतवादः। अत्र द्वैतस्य स्थानं नास्ति इति कृत्वा अन्यथा ज्ञानस्य आवश्यकता नास्ति, स्वस्य ज्ञानं प्राप्तव्यमस्ति। अन्यथा ज्ञानं न, यथार्थ ज्ञानं, वास्तविकं ज्ञानम्, आभ्यन्तरित जगतः ज्ञानं, बाह्य जगतः ज्ञानं द्वैत ज्ञानम्, आभ्यन्तर जगतः ज्ञानम् अद्वैत ज्ञानम्। एवं च अत्र भगवत्पादैः प्रोक्तं यदा मनुष्यः साक्षात्कारं करोति वा साक्षात्कारस्य प्रतीतिः भवति चेदेव तस्मिन् क्षणे एतस्य अद्वैत ज्ञानस्य, आत्मज्ञानस्य, तत्त्वज्ञानस्य, रहस्य विद्यायाः, आत्मविद्यायाः तत्र क्षणिकः तु क्षणिकः किन्तु परिचयः भवति। श्रीमद्भागवत महापुराणे प्रथमस्कन्धे देवर्षि नारदः स्वपूर्वजन्मनः कथां श्रावयति, वेदव्यासः शृणोति। तस्मिन् समये देवर्षि नारदः कथयति महापुरुषाणां सान्निध्यं मया लब्धमस्ति, तेषां भोजनानन्तरं तेषां पात्रात् एव अवशिष्टं भोजनं मया भुक्तमस्ति, येन कारणेन मम मतिः निर्मला जाता। तत्प्रभावेण मया भवतु क्षणिकं तु क्षणिकं किन्तु भगवतः सान्निध्यं लब्धम्। पश्चात् भगवता उक्तं यद् एतस्मिन् जन्मनि एतावती एव प्रतीतिः भविष्यति, अग्रिमजन्मनि अधिकमात्रायाम् एतस्य स्मरणपूर्वकं सद्वासनायाः शुभफलरूपेण अधिकां प्रतीतिं प्राप्स्यसि। तथापि देवर्षि नारदः सन्तुष्टः, भवतु एतस्मिन् जन्मनि एतावती प्रतीतिः पर्याप्ता वर्तते, अग्रिमजन्मनि भविष्यति यद्वा तद्वा भविष्यति, किन्तु तस्य अनुसन्धानं भवति तद्वरम्। तर्हि अत्रापि उक्तं वर्तते साक्षात्कारस्य एकः क्षणः अपि महत्त्वपूर्णः अस्ति। साक्षात्काररहितस्य सम्पूर्णस्य जीवनस्य किमपि मूल्यं नास्ति, किन्तु कदाचित् कुत्रचित् कस्मिंश्चित् अयं क्षणः यदि उपस्थितः भवति, यस्मिन् क्षणे तेन साक्षात्कारस्य अनुभवः कृतः चेत् सः क्षणः उत्तमः।
तत्र आत्मनः प्राधान्यमस्ति चेदेव अयं क्षणः आगच्छति। यस्य मनुष्यस्य जीवने आत्मा एव केन्द्रस्थाने अस्ति, परमात्मा वा गुरुः कृपां कृत्वा एकवारम् एतादृशस्य क्षणस्य उपस्थितिः भवेत् तथा कुर्वन्ति। एकः क्षणः एतादृशः आगच्छति एव, किन्तु कस्य जीवने आगच्छति? यस्य जीवने आत्मा केन्द्रस्थाने अस्ति। संसारः केन्द्रस्थाने अस्ति, शरीरं केन्द्रस्थाने अस्ति, मनः केन्द्रस्थाने अस्ति, बुद्धिः केन्द्रस्थाने अस्ति चेत् इदं भवितुं नार्हति। किन्तु यथा यथा आत्मा प्रेरयति तथा तथा, यथा दुर्योधनः वदति केनापि देवेन हृदि स्थितेन यथा नियुक्तोऽस्मि तथा करोमि, सः यथा मां नियोजयति तथा अहं करोमि, तत्रापि तस्य समर्पणं तु वर्तते एव। पाण्डवेभ्यः भगवान् शुभानि कर्माणि कारयन्ति चेत् तत्रापि प्रेरकः कृष्णः। मम जीवने शुभानि कर्माणि न भवन्ति, तथापि यानि कर्माणि भवन्ति तस्य प्रेरकस्यापि प्रेरकस्तु तत्रैव कृष्णः। अत्र अस्माभिः तद्ज्ञेयमस्ति यत् आत्मानं विहाय अन्यत् सर्वं भावरहितम् अस्ति। आत्मनः एव भावः, अन्येषां सर्वेषां पदार्थानां वस्तूनाम् अभावः। अयं साक्षात्कारः, इयम् अनुभूति अखण्डिततया तैलबिन्दुरिवाम्भसि, तैलधारया यथा तैलधारा भवति तद्वत् नैरन्तर्येण इदं चिन्तनं भवति चेत्, कीटभ्रमरन्यायेन इदं भवति चेत् नान्यथा न। एतदत्र उक्तम्। कारणम् अयम् आत्मा पूर्णः, पूर्णस्य प्रतीतिः कर्तव्या वर्तते। अपूर्णस्य प्रतीतिः अपूर्णा भवति, पूर्णस्य प्रतीतिः पूर्णा भवति। भवतु सा क्षणात्मिका अस्ति, तथापि सः क्षणः अपि पूर्णः। एवं च पूर्णं जीवनं गच्छति किन्तु प्रतीतिः न भवति चेत् एतत् जीवनमपि भवतु वर्षदृष्ट्या कदाचित् पूर्णम्, अन्यथा अपूर्णम् एव इति अत्र प्रोक्तम्। ततः अग्रे पुनः भगवत्पादाः निरूपयन्ति यदिदं सकलं विश्वं नानारूपं प्रतीतमज्ञानात् तत्सर्वं ब्रह्मैव प्रत्यस्ताशेष भावना दोषम्। आर्यावृत्तं पदच्छेदः। यत् इदं सकलं विश्वं नानारूपं प्रतीतम् अज्ञानात् तत् सर्वं ब्रह्म एव प्रत्यस्त अशेष भावना दोषम् इति पदच्छेदः। बहु सरलः अयं श्लोकः। इदं सम्पूर्णं विश्वम् अज्ञानवशात् अज्ञानकारणेन विविधेषु रूपेषु प्रतीयते। अस्माभिः विचार्यते यदयं पर्वतः, अयं समुद्रः, अयं वृक्षः, इयं नदी, इयं धेनुः, अयं खगः, विभिन्नतया भवतु परमात्मनः सृष्टौ वैविध्यम् अस्ति, किन्तु वैविध्यतायां सत्याम् अपि एकसूत्रता वर्तते। अत्र उक्तमस्ति यत् इदं सकलं विश्वं नानारूपं प्रतीतमज्ञानात्, अज्ञानात् नानारूपं प्रतीतम्। अज्ञानमस्ति तावत् कालपर्यन्तं सर्वं भिन्नं भिन्नं दृश्यते, किन्तु यदा ज्ञानं जागृतं भवति चेत् तत्र अभिन्नता आगच्छति, अभेददृष्टि आगच्छति, अद्वैतभावः आगच्छति। विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः। एते समदर्शि पंडिताः के सन्ति? ये समदर्शिनः सन्ति, सर्वत्र समानरीत्या ते पश्यन्ति। विद्या विनय संपन्ने ब्राह्मणे यादृशः भावः, यादृशी दृष्टिः। विद्या विनय संपन्ने ब्राह्मणे गवि हस्तिनि। अत्र सर्वाण्यपि पदानि प्रायः सप्तमी एकवचने सन्ति, किन्तु तत्र अभेद दृष्टिः, पंडिताः समदर्शिनः। यदि परमात्मा समान रूपेण सर्वत्र अस्ति चेत् समान रूपेणैव सर्वत्र तस्य दर्शनं कर्तव्यम् इति भावः। पंडिताः समदर्शिनः, समान दृष्टिः। विषमा दृष्टिः चेत् द्वैतं चेत् अज्ञानं, किन्तु समाना दृष्टिः चेत् अद्वैतम् इदं ज्ञानम्।
अत्र उक्तं प्रतीतम् अज्ञानात्। अज्ञानात् नानारूपं प्रतीतम्। अत्र नानारूपं नाम लघुरूपं न, अपितु विविधानि रूपाणि। इदम् एतस्य रूपम् अस्ति, एतद् रूपम् एतस्य अस्ति इति रूपे वैविध्यं यद् दृश्यते, किन्तु तद् रूपं वैविध्यं दृश्यते, किन्तु वास्तविकतया तद् रूपं वैविध्यं नास्ति, एकमेव अस्ति, समानम् अस्ति, सर्वेषु अस्ति। तत्सर्वं ब्रह्मैव। नानारूपं नाम रूपेषु यत् वैविध्यं दृश्यते तद् वैविध्यं नास्ति, समानम् अस्ति, तत् समानं रूपम् एव ब्रह्मरूपम् इति अत्र प्रोक्तम्। प्रत्यस्त अर्थात तस्मात् भिन्नम् अशेषम् भावना दोषम्। विचाराणाम् एका सीमा अस्ति, विचाराणाम् एका मर्यादा अस्ति, एका अवस्था अस्ति इति कृत्वा अस्माभिः तद् न प्रतीयते, तद् नानुभूयते, नान्यथा तत्तु तथैव वर्तते, तत्तु तथैव वर्तते। किन्तु अस्माकं विचाराणाम् एका सीमा अस्ति, एका मर्यादा अस्ति, ततः उपरि अस्माभिः विचारणीयमस्ति, किन्तु वयं न विचारयामः। जगति विद्यमानाः पदार्थाः विविधरूपेण अस्माभिः अवलोक्यन्ते, सा एका अस्माकं मर्यादा, विचाराणां सा एका सीमा। किन्तु यदि उपरिष्टाद् विचार्यते, यदा वयं भूमौ भवामः चेद् वयं विचारयामः यद् अयं ग्रामः अस्ति, अयं ग्रामः अस्ति, इदं स्थानमस्ति, इदं स्थानमस्ति। किन्तु यदा व्योमयानेन वयम् उपरि गच्छामः चेद् वयं न जानीमः यदत्र पर्वतः कुत्र अस्ति, नदी कुत्र अस्ति, मोहमयी नगरी कुत्र अस्ति, कर्णावती कुत्र अस्ति, गिर सोमनाथ जनपदः कुत्र अस्ति। यावद् भूतले अस्ति तावद् वयं लघु लघु विचारयामः। अस्माकं विचाराणां काचिदेका सीमा भवति, यद् अयं भागः अनेन नाम्ना प्रसिद्धः वर्तते, अयं देवालयः अस्ति, अयं विद्यालयः अस्ति, अयं ग्रन्थालयः अस्ति, अयं जनः अनेन नाम्ना वर्तते। किन्तु यदा व्योमयानेन उपरि गच्छामः चेद् वयं न जानीमः कुत्र देवालयः, कुत्र ग्रन्थालयः, कुत्र विद्यालयः, तद् वयं न जानीमः। समानदृष्ट्या सर्वं दृश्यते। यथा अस्माभिः यानेन यद् उन्नतं स्थानं प्राप्तं पश्चात् भेददृष्टिः गता, तद्वत् अध्यात्ममार्गेऽपि विचारदृष्ट्यापि अस्माकं यदि उन्नतिः भवति, ऊर्ध्वगतिः भवति, यात्रा उन्नता भवति चेत् लघु लघु विचाराः न भवन्ति। यथा अयं निजः परो वेति गणना लघुचेतसाम्, उदारचरितानां तु वसुधैव कुटुम्बकम्। महोपनिषत् इति ग्रन्थे अयं मन्त्रः अस्ति, अयं श्लोकः नास्ति। वसुधैव कुटुम्बकम् इति वाक्यं नास्ति, मन्त्रांशः अस्ति। तर्हि अयं मम अस्ति, अयं परकीयः अस्ति इति तु गणना लघुचेतसाम्, येषां चित्तं लघु अस्ति, संकीर्णम् अस्ति, ते तथा विचारयन्ति, नान्यथा। तर्हि यावद् अस्माकं स्थितिः भूतले अस्ति तावत् कालपर्यन्तं भेददृष्टिः अस्ति। किन्तु इतः यदि वयम् ऊर्ध्वं गच्छामः, साधनया ऊर्ध्वं गच्छामः वा साधनेन ऊर्ध्वं गच्छामः, साधनेन नाम व्योमयानेन, व्योमयानमिति एकं साधनं, तेन साधनेन यदि वयम् उपरि गच्छामः पश्चात् ज्ञानं न भवति। किं ज्ञानं न भवति? यद् अयं कः भागः अस्ति, किं स्थानमस्ति, तद्वयं न जानीमः। व्योमयानात् अस्माभिः उपरिष्टात् अवलोक्यते चेत् तथैव विचार्यते यत् भूभागः अस्ति, धरणी अस्ति, धरा अस्ति, पृथ्वी अस्ति। किन्तु अधः आगच्छामः चेत् वयं विचारयामः, अयं ग्रामः अस्ति, इयं नगरी अस्ति, अयोध्या, मथुरा, माया, काशी, काञ्ची, अवन्तिका, पुरी, द्वारावती चैव सप्तैता मोक्षदायिका। सर्वाः अपि नगर्यः मोक्षदायिन्यः सन्ति। किन्तु अयोध्या अत्र अस्ति, मथुरा अत्र अस्ति इति अस्माकं स्थितिः भूतले अस्ति चेत् तथा भागं कृत्वा दर्शयितुं शक्यते। किन्तु यदि उपरि वयं भवामः, व्योमयाने यदि वयं भवामः चेत् कया रीत्या ज्ञातुं प्रभवामः यत् कः ग्रामः कुत्र अस्ति इति। तद्वत् अध्यात्ममार्गे अपि यदि ऊर्ध्वगतिः भवति पश्चात् भेददृष्टिः अधोभागे न भवति।
ऊर्ध्वगतिः अस्ति चेत् भेददृष्टिः नास्ति। ज्ञानं लब्ध्वा एका अवस्था आगच्छति, पश्चादेव पंडिताः समदर्शिनः इति उक्तम्। अत्र पंडिताः नाम शास्त्रेषु एव येषां बुद्धिः क्रीडां करोति ते पंडिताः सन्ति, ते समदर्शिनः सन्ति, सर्वत्र समानभावे एव ते सन्ति। भवतु वयं तथा विचारयामः यत् धेनुः पूज्या अस्ति, सूकरः पूज्यः नास्ति। सूकरः वा कुक्कुरः पूज्यः नास्ति, किन्तु अत्र भगवान् कथयति शुनि चैव श्वपाके च पंडिताः समदर्शिनः। कश्चित् ज्ञानी अस्ति, कश्चित् चाण्डालः अस्ति, किन्तु विद्वान् पुरुषः तथा विचारयति यद् एतयोः द्वयोः मध्ये तत्त्वम् एकं समानं विराजते, अतः अत्र भेदः न कर्तव्यः, द्वैतभावः अत्र नावश्यकः। अत्र उक्तं वर्तते यत् तत्सर्वं ब्रह्मैव इति ज्ञातम्। यावत् द्वैतभावः अस्ति तावत् प्रपञ्चः अस्ति, प्रपञ्चः नाम संसारः इति अत्र उक्तम्। अस्माभिः परितः यद् अवलोक्यते तत्र भेददृष्टिः अस्ति इति कृत्वा भवतु सर्वेषामपि पदार्थानां विविधानि नामानि सन्ति, किन्तु अन्ततो गत्वा तदेकमेव तत्त्वमस्ति इति कथनस्य तात्पर्यं वर्तते। अत्र उक्तं वर्तते अस्माभिः परितः यदवलोक्यते तेषां सर्वेषां वस्तूनां पदार्थानां कारणम् एकं ब्रह्म एव अस्ति, तर्हि तदेकम् अस्माभिः नावलोक्यते। आभूषणानि विविधानि सन्ति, एकम् आभूषणं कण्ठे धृतमस्ति, एकम् आभूषणं कर्णे धृतमस्ति, एकम् आभूषणं कदाचित् मस्तके धृतमस्ति, एकम् आभूषणम् अत्र हस्ते धृतमस्ति, किन्तु तानि आभूषणानि सन्ति, किन्तु तेषु आभूषणेषु यत् सुवर्णम् अस्ति तत्तु एकमेव अस्ति सर्वत्र। भवतु मस्तके अस्ति, कर्णे अस्ति, नासिकायाम् अस्ति, कण्ठे अस्ति वा हस्ते अस्ति वा पादयोः अस्ति, किन्तु तद् नाम्ना आभूषणं भिन्नं भिन्नम् अस्ति, किन्तु सुवर्णदृष्ट्या तु तदाभूषणं समानम् एव। अस्माभिः तन्न विचार्यते इति कृत्वा लघुचेतसाम् इदं कथनमस्ति। अत्र द्वैतभावः अस्ति। अस्माभिः संज्ञा प्रदत्ता, कश्चित् कर्णे धरति चेत् कर्णस्य आभूषणं, कण्ठे धरति चेत् कण्ठस्य आभूषणं, हस्ते धरति चेत् हस्तस्य आभूषणं, पादे धरति चेत् पादस्य आभूषणं, किन्तु अस्माभिः सुवर्णं यदि सुवर्णस्य आभूषणानि सन्ति चेत् अस्माभिः सुवर्णमेव वक्तव्यमस्ति, यत् अत्र मया सुवर्णं धृतम्, अत्र मया सुवर्णं धृतम्, किन्तु तस्य आभूषणस्य नाम अस्ति इति कृत्वा अस्माभिः पृथक्तया उच्यते, किन्तु वास्तविकतया अवलोक्यते चेत् तत्र सर्वत्र सुवर्णमेव अस्ति। पुष्पे गन्धं, तिले तैलं, काष्ठे अग्निं, पयसि घृतम्, इक्षौ गुडं, तथा देहे पश्यात्मानं विवेकतः। प्रसिद्धः श्लोकः, पूर्वम् अस्माभिः ज्ञातः अयं श्लोकः, ज्ञातपूर्वः श्रुतपूर्वः अयं श्लोकः। अतः यावत् कालपर्यन्तम् अस्माभिः परितः यद् अवलोक्यते तत्र पदार्थानां वस्तूनां विविधानि नामानि सन्ति, किन्तु पारमार्थिकदृष्ट्या तेषां सर्वेषां वस्तूनां पदार्थानां मूलम् एकं ब्रह्म एव अस्ति। तद् ब्रह्म तत्त्वम् एव विविध नाम्ना प्रसिद्धं जातम्, किन्तु तद् न विस्मर्तव्यम्। भगवान् कथयति एकोऽहं बहुस्यां प्रजायै, अहं प्रजायै विविधानि रूपाणि धृत्वा आगच्छामि। भगवद्गीतायां भगवान् कथयति 10मे अध्याये अर्जुनमुद्दिश्य अहम् अत्र अनेन नाम्ना अस्मि, अत्र अहम् अनेन नाम्ना अस्मि, अत्र अनेन नाम्ना अस्मि इति पृथक् कृत्वा सर्वं दर्शयति। 11 अध्याये पुनः विश्वरूपदर्शने यत् सर्वं भिन्नतया दर्शितं तत् सर्वम् एकस्मिन् स्वरूपे एव पुनः तद् दर्शितम्। विविधेषु स्थलेषु अहमस्मि, विविधानि स्थलानि मयि सन्ति इति द्विविधं रूपं परमात्मना प्रदत्तम्। 10मोऽध्यायः विभूतियोगः भेदं कृत्वा दर्शयति, किन्तु भेदं कृत्वापि स्वात्मानमेव दर्शयति। अहं कुत्र कुत्र अस्मि इति 10मोऽध्यायः, मयि किं किम् अस्ति इति 11ओऽध्यायः विश्वरूपदर्शनयोगः। एवं प्रकारेण परमात्मा एकः एव अस्ति, किन्तु विभक्ततया सर्वत्र अवलोक्यते चेत्
भवतु अश्वत्थः सर्ववृक्षाणाम् इति उक्तम्, द्वन्द्वः सामासिकस्य इति उक्तम्, गायत्री छन्दसामहम् इति उक्तम्, रामः शस्त्रभृताम् इति उक्तम्, ऋतूनां कुसुमाकरः इति उक्तम्, सरसामस्मि सागरः। एवं प्रकारेण विविधानि रूपाणि दर्शितानि, किन्तु तत्र तत्र अहमस्मि इति तेन उक्तमस्ति। अहं तु अस्म्येव। तद्वत् अस्माभिः सर्वत्र कदाचित् भेददृष्ट्या एतदस्ति किन्तु एतस्मिन्नपि अस्ति इति भावः कर्तव्यः। अयं सागरः अस्ति, इयं नदी अस्ति इति भेदः कृतः। तर्हि प्रथमा विभक्तौ भेदः न कर्तव्यः, तत्र सप्तमी विभक्ति आवश्यकी वर्तते। सप्तमी विभक्तिः बहु महत्वपूर्णा अस्ति इति कृत्वा अत्र पुनः अस्माभिः यदि वक्तव्यमस्ति चेत् किं वक्तव्यम्? अयं सागरः, इयं नदी, एतद् न, अस्मिन् सागरे अस्यां नद्याम् अपि तत्तत्त्वम् अस्ति, सः अस्ति इति अस्माभिः सप्तमी विभक्तिः तत्र प्रयुज्यते चेत् ज्ञातुं शक्यते। अयं पर्वतः अस्ति तथा न वक्तव्यम्, एतस्मिन् पर्वते अपि अस्ति, सप्तमी विभक्तिः। एवं प्रकारेण यदि अवलोक्यते चेत् ज्ञातुं शक्यते। अस्माभिः प्रथमा विभक्ति एव प्रयुक्ता, अयं विद्यालयः, अयं देवालयः, अयं रुग्णालयः, इयं पाठशाला, एवं प्रकारेण भेदं कृत्वा अस्माभिः दृश्यते। किन्तु विद्यालयेऽपि अस्ति, ग्रन्थालयेऽपि अस्ति, देवालयेऽपि अस्ति, रुग्णालयेऽपि अस्ति, भोजनालयेऽपि अस्ति, भजनालयेऽपि अस्ति। सप्तमी विभक्ति प्रयुज्यते चेत् सर्वत्र अस्ति। तत्र विभूति योगे भवतु तत्र षष्ठी विभक्ति प्रयुक्ता वर्तते, किन्तु अन्ततो गत्वा निरूपयति। किं निरूपयति? यत् गायत्री छन्दसामहम् अश्वत्थः सर्ववृक्षाणाम्। तर्हि वृक्षाणाम् अश्वत्थः, तत्र परिचयः प्रदत्तः। वृक्षाः बहवः सन्ति, किन्तु तेषु वृक्षेषु अश्वत्थवृक्षे अहम् अस्मि। पश्चात् अहमिति पदं यस्मै प्रयुक्तमस्ति स एव पुनः अन्यत्र अस्ति। उच्चैश्रवसमश्वानाम् ऐरावतं गजेन्द्राणाम् इति भगवान् वदति। अश्वेषु अहम् उच्चैश्रवा, गजेषु अहम् ऐरावतः। तादृशः भावः तत्र दर्शितः वर्तते। तर्हि एवं प्रकारेण यदि अभेददृष्ट्या अस्माभिः सर्वम् अवलोक्यते चेदेव ज्ञातुं शक्यते, नान्यथा न। भेददृष्टिः अस्ति तावदज्ञानमस्ति, अभेददृष्टिः अस्ति तदेव ज्ञानमस्ति। कालः सञ्जातः इति कृत्वा अयं जनः द्वाभ्यां श्लोकाभ्याम् अत्रैव विरमति। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।